अथ ते संप्रक्ष्यामः सत्ताः सवणे विधिं सहायैर्वसुभिश्चैव प्रायः साध्यो विधिस्मृतः दैवज्ञं तु समाहूय मुहूर्तं प्रच्छयेत् ततः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत् नवस्य आश्विनोर्जौ च माघशीर्षः सुचिर्नवः एते मासा कथारम्भे श्रोतॄणां मोक्षसूचिकाः मासानां विप्रहेयानि तानि त्याज्यानि सर्वथा सहायाश्चेतरे तत्र कर्तव्यास्योद्यमाश्च ये देशे देशे तथा सेयं वार्ता प्रेस्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः दूरे हरिकथा केचित् दूरे चाच्युतकीर्तना स्त्रियः श्रोत्रादयो ये च तेषां बोधो यतो भवेत् देशे देशे विरक्ता ये वैष्णवाः कीर्तनोत्सुकाः तेष्वेव पत्रं प्रेष्यं च तल्लेखनमितीरितं सतां समाजो भविता सप्तरात्रं सुदुर्लभा अपूर्वरसरूपैव कथा चात्र भविष्यति श्रीभागवत पीयूषपानाय सलम्पटा भवन्तश्च तथा शीघ्रमायात प्रेम तत्परा नावकाशः कदाचित् चेत् दिनमात्रं तथापि तु सर्वथागमनं कार्यं क्षणोत्रैव सुदुर्लभा एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत् तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं शोधनं मार्जनं भूमेर्लेपनं धातुमण्डलं लोहोपस्कर मुद्धृत्य ग्रहकोणे निवेशयेत् अर्वाक् पञ्चाहतो यत्नादास्तीर्णानि प्रमेलयेत् कर्तव्यो मण्डपः प्रोच्चैः कदलीखण्डमण्डितः फलपुष्पदलैर्विश्ववितानेन विराजितः चतुर्दिक्षुध्वजारोपो बहुसम्पद्विराजितः ऊर्ध्वं तत्रैव लोकाश्च कल्पनीयाः सविस्तरं तेषु विप्रावृत्ताश्च स्थापनीयाः प्रबोधितः पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्यमासनं परिकल्पयेत् उदङ्मुखो भवेद् वक्ता सोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेत् भवेद् वक्ता सोता चोदङ्मुखस्तदा अथवा पूर्वदिग्गेया पूज्य पूजकमध्यतः सोतृणामागमे प्रोक्ता देशकालादिको विधि विरक्तो वैष्णवो विप्रो वेदशास्त्रविशुद्धिकृत दृष्टान्तकुशलो धीरो वक्ता कार्योति निःस्पृहः अनेक धर्मभ्रान्तास्त्रैणाः पाखण्डवादिनः शुकसातकथोच्चारे त्याच्यास्ते पंडिताः वक्तोपाश्वे सहायार्थम् अन्य स्थाप्यस्तथाविधः पंडितः संशयच्छेत्ता लोकबोधन तत्परः वक्ता क्षौरं प्रकर्तव्यं दिनादर्वाप्तये अरुणोदये सौ निर्वर्त्य शौचं स्नानं समाचरेत् नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वप्रयत्नतः कथा विघ्नविघाताय गणनाथं पूजयेत् पितॄन् सन्तर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तथा कृष्णम् उद्दिश्य मन्त्रेण आचरेत् पूजाविधिं क्रमात् प्रदक्षिणनमस्कारान् पूजान्ते स्तुतिमाचरेत् संसार सागरे मग्नं दीनं मां करुणानिधे कर्ममोहं गृहीतांगं मामुद्धर भवार्णवात् श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता ततस्तु श्रीफलं दत्त्वा नमस्कारं समाचरेत् स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्षा कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा तया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं दीनवच प्रोच्य वक्तारं च पूजयेत् सम्भूस्य वस्त्रभूषाभिपूजान्ते तं च संस्तवेत् शुकरूपोदज्ञ सर्वशास्त्रशारदा एतत्कथा प्रकाशेन मद्ज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यस्य यसे मुदा सप्तरात्रमिधा शक्त्या धारणीयस्य एव हि वर्णं पञ्चविप्राणां कथाभङ्गनिमित्तये कर्तव्यं तैर्हरेर्जाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यां सदा कीर्तनकारिणः दत्त्वा सम्पूज्य दत्ताज्ञा स्वयमासनमाविशेत् लोकवित्तधरागार पुत्रचिन्तां व्युदस्य च कथायुक्त शुद्धमतिः स लभेत् फलमुत्तमम् आसूर्योदयमारभ्य सार्धतिप्रहरान्तकं वाचनीया कथा सम्यक् धीरकण्ठं सुधीमता कथाविरामः कर्तव्यो मध्याह्ने घटिकाद्वयं तत्कथामनुकार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्रजयार्थं हि लघ्वाहारः सुखावः हविष्यान्नेन कर्तव्यो ह्येकवारं कथार्थिनः उपोष्य सप्तरात्रं वै शक्तिश्चेत् शृणुयात् तदा गतपानं पयःपानं कृत्वा वै शृणुयात् सुखं फलाहारेण वा भाव्यम् एकभुक्तेन वा पुनः सुखसाध्यं भवेत् यत्तु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कथा श्रवणकारकं नोपवासो वरः प्रोक्तः कथा विघ्नकरो यदि सप्ताहवेतनां पंसां नियमान् शृणु नारद विष्णुदीक्षाविहीनानां नाधिकारः कथा सभे ब्रह्मचर्यमतः सुप्ति पत्रावल्यां च भोजनं तथा समाप्तौ भुक्तिं च कुर्यान्
नित्यं कथावृत्ति द्विदलं मधुतैलं च गरिष्ठान्नं तथैव च भावदुष्टं परियोषितं जय्यान् नित्यं कथावृत्ति कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरयेत् कथावृत्ति वेदवैष्णवविप्राणां गुरुगोवृत्तीनां तथा श्रीराजमहतां निन्दां वर्जयेत् कथावृत्ति रजस्वलान्त्यजम्लेच्छ पतितव्रात्यकैस्तथा द्विड वेद बाह्यैश्च नवदेत्य कथावति सत्यं शौचं दयां मौनमार्जवं विनयं तथा उदारमानसं तद्वद्देवं कुर्यात् कथावति दरिद्रश्च क्षयरोगी निर्भाग्यः पापकर्मवाद अनपत्यो मोक्षकामश्रमयाच्च कथामिमाम् अपुष्पाकाकवन्द्या च वन्द्या या च मतार्भका स्तवद्गर्भा च या नारी तया साभ्या प्रयत्नता एतेषु विधिनाश्रावेत् तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवं कृत्वाव्रतविधि मुद्यापनमथाचरेत् जन्माष्टमी व्रतम् इव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायोरोद्यापनाङ्क्षिभः श्रवणेनैव पूतास्ते निष्कामा वैष्णवायतः एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजाकार्यातिभक्तितः प्रसाद तुलसी माला श्रोत्रभ्यश्चाथ दीयतां मृदंगताल ललितं कर्तव्यं कीर्तनं तथा जयशब्दं नमः शब्दं शङ्खशब्दं चकारेत् विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयतां विरक्तश्चेत् भवेत् श्रोता गीतावाच्या परेहनि गृहस्थश्चेत् तदा होमकृतभ्यः कर्मशान्तये प्रतिश्लोकं तु जुह्याद्विधिना दशमस्य च पायसं मधुसर्पिश्च तिलान्नादिकसंयुतम् अथवा हवनं कुर्यात् गायत्यासु समाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमाशक्तो बुधो होम्यं दद्यात् तत् फलसिद्धये नानाच्छिद्रनिरोधार्थं न्यूनताधिकतानयो दोषयोपशमार्थं च पठेन्नाम सहस्रकं तेन स्यात् सफलं सर्वं नास्त्यस्मादधिकं यतः द्वादश ब्राह्मणान् पश्चात् भोजयेन् मधुपायसै दद्यात् सुवर्णं धेनुं च उतपूर्णत्वहेतवे शक्तौ फलत्रयमिदं स्वर्णसिंहं विधाय च तत्तास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्पूज्यावाहनाद्यैस्तदुपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यै पूजिताय तात्मने आचार्याय सुधीर दत्त्वा मुक्तस्याद्धौ बन्धनम् एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यात् न संशयः कुमारा ऊचु इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते सोत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यां मुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथा विदितो देवं तुष्टुः पुरुषोत्तमं तदन्ते ज्ञानवैराग्यभक्तीनां पुष्टतापरं तारुण्यं परमं चाभूत् सर्वभूतमनोहरं नारदश्च कृतार्थोऽभूत् सिद्धे स्वीये मनोरथे पुलकीकृत सर्वाङ्गः परमानन्दसम्भृतः एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गदया वाचा तानुवाच कृताञ्जलिः नारद उवाच धन्योऽस्म्यनुग्रहीतोऽस्मि भवद्भिः करुणापरे अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्येत बोधना वैकुण्ठस्थो यतः कृष्णश्रवणाद्यस्य लभ्यते सोत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा तत्रायौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमा कथावसानेन जलाभपूर्णः हेम्णा पठन् भागवतं शनैः दृष्ट्वा सदस्या परमोरुतेजसं सद्यः समुत्थाय ददुर्महासनं प्रीत्यासुरस्य पूजयत् सुखं स्थितो वदत्संस्मृतामलां गिरं श्रीशुक उवाच निगमकल्पतरुर्गलितं पुनं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका विभावुका धर्मप्रोज्जितगैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुशब्दं तापत्रयोर्मूलनं श्रीमद्भागवते महामुनिकते किं वा परैरीश्वरः सद्यो यद्वर्ध्यते प्रकृतिभिः शुश्रूषुभिश्चक्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंस्य नियममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्येत् नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अतः पिबन्तु सद्भाग्या महामा मुञ्चतकर्हिचित् सोत उवाच एवं ब्रुवाणे सति बादरायणौ मध्ये सभायां हरिराविरासीत् प्रहलादफाल्गुनादिभिर्व्रतस्वरस्तिव पूजयच्छतान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रे कीर्तनमग्रतस्तदा भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय प्रहलादस्ताल्धारी तरलगतितया चोद्धवः कांस्यधारी वीणाधारी सुरस्तिस्वरकुशलतया रागकर्तार्जुनोऽभूत् इन्द्रो वादीन्मृदङ्गं जय जय सुकरा कीर्तने ते कुमारा यत्राग्रे भाववक्ता सरसरचनया
व्यासपुत्रो बभूव ननर्थमध्येत्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसां लौकिकं कीर्तनमेतदीक्ष्य हरिप्रसन्नोऽपि वचोब्रवीत्तत् मत्तो वरं भाववृताद्वृत्वं पीतः कथा कीर्तनतोऽस्मि साम्प्रतं श्रुत्वे च तद्वाक्यमतिप्रसन्नाः प्रेमार्धचित्ता हरिमूचिरेते नगाहगाथासु च सर्वभक्तैरेभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूरणीयस्तथेति चोक्त्वान्तरधीयताच्युतः ततो नमत्तच्चरणेषु च नारदस्तथा सुकादीनपि तापसांश्च अथ प्रहृष्टाः पैनष्टमोहाः सर्वे ययुः पीतकथामितास्ते भक्तिस्तुताभ्यां सह रक्षिता सा शास्त्रे स्वकीयेऽपि तदाशुकेन अतो हरिर्भागवतस्य सेवनाच्चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां माया पिशाची परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति सौनकुवाच सुखेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः स्वरसये कदा ब्रह्मैश्छिन्दिमे संशयत्वं सूत उवाच आकृष्णनिर्गमात्तेन सद्वर्षाधिकगते कलौ नवमीतोऽध्वस्ये च कथारम्भं शुको करोत् परिच्छिच्छवणान्ते च कलौ वर्षसनद्वये शुद्धेषु च नवम्यां च धेनुजो कथयत् कथां तस्मादपि कलौ प्राप्ते 300 सति ऊचुरुर्जेसिते पक्षे नवम्यां ब्रह्मणस्तुता इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मष नाशनं च मुक्त्येके हेतुमिह भक्तिविलासकारी सन्तकथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवयाख्यम् स्वपुरुषमपि वीक्ष्य पार्श्वहस्तं वदति यमकिल तस्य कर्णमूले परिहर भगवत्कथासु मत्तान् प्रभुरहमन्य नृणान्न वैष्णवानाम् असारे संसारे विषयविसंगाकुलधिय असारे संसारे विषयविसंगाकुलधिय क्षणार्थं क्षेमार्थं पिबत शुकगाथा तुलसुधां किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सितकथे परिचित्साक्षी यच्छवणगत मुक्त्युक्तिकथने रसप्रवाह संस्थेन श्रीशुकेनेरिता कथा कण्ठे सम्बध्यते येन स वैकुण्ठप्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपति निगदितं ते शास्त्रपुञ्जं विलोक्य जगति शुककथातो निर्मलं नास्ति किञ्चित् पिब परसुखहेतोर्द्वादशस्कन्धसारम् एतां यो नियततया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते यथार्थ्यान्न हि भुवने किमप्यसाध्यम् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये सवर्णिधिकथनं नाम षष्ठः श्रीमद्भागवत